भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषभारूढाय भीमाय व्याघ्रजन्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलित रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमदेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्य प्रशान्ताय साय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरज्ञाय वामदेवाय मङ्गलम् सद्योजाताय सर्वाय भव्यज्ञानप्रदायिनि सानाय नमस्तुभ्यं पञ्चवक्राय मङ्गलं सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वार्थसिद्धिमाप्नोति ससायुज्यं ततः परम्